ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहमस्मि डॉक्टर राजकुमार मिश्रः। अहं साम्प्रतं राष्ट्रीयसंस्कृतसंस्थानेन सञ्चालिते हरियाणा संस्कृतविद्यापीठे आदर्शमहाविद्यालये सहायकाचार्यपदे कार्यरतोऽस्मि। अहं भवतां समेषां पुरस्तात् काव्यप्रकाशस्य त्रयोदशं पाठं प्रस्तौमि। भवन्तः अनुव्यवसायात्मकं सिद्धान्तं पठितवन्तः इतः पूर्ववर्तिनि पाठे। तदनन्तरम् एकः अन्योपि सिद्धान्तः वर्तते, ज्ञातता सिद्धान्तः। ज्ञातता सिद्धान्ते किं किम् अस्ति इति भवन्तः प्रस्तूयमान पाठे पठिष्यन्ति। मीमांसकानां ज्ञातता सिद्धान्तः नैयायिक अनुव्यवसाय सिद्धान्तात् किञ्चिन् मात्रं भिन्नः। नैयायिकैः अयं घटः इति ज्ञानानन्तरं तस्मादेव शब्दात् घटज्ञानवानहम् उताहो घटमहं जानामि रूप अनुव्यवसायोत्पत्तिः स्वीकृता आसीत्, किन्तु मीमांसकैः अनुव्यवसायस्थाने ज्ञातता धर्मोत्पत्तिः मन्यते विषयेऽस्मिन्। मीमांसकमते अयं घटः इत्याकारक ज्ञानानन्तरं ज्ञातो मया घटः इत्याकारिका प्रतीतिर्जायते। प्रतीतौ अस्यां घटे विद्यमानो ज्ञातता धर्मः भासते। अयं धर्मः ज्ञानात् पूर्वं घटे नासीत्, ज्ञानानन्तरम् आगतः, अतः सः ज्ञानात् उत्पन्नः। ज्ञानं तस्य कारणं विना कार्योत्पत्तिः न जायते, अतः ज्ञानं विना ज्ञातता धर्मोऽपि घटे उद्भवितुं न शक्नोति। किन्तु ज्ञातता धर्मः घटे उत्पन्नः, अपि च घटो मया ज्ञातः इत्यस्यां प्रतीतौ भासते, अतस्तस्य कारणं ज्ञानम् अवश्यं भवेत् इत्ययं ज्ञातता सिद्धान्तः। अनुव्यवसाय ज्ञातता सिद्धान्तयोर्भेदः वर्तते कश्चन। स भेदः कथमस्ति इति भवतां समेषां पुरस्तात् उपस्थापयामि। नैयायिकमते ज्ञानस्य ग्रहणम् अनुव्यवसायेन भवति, तथा मीमांसकमते ज्ञानस्य ग्रहणं ज्ञातता धर्मिणः भवति। नैयायिकानाम् अनुव्यवसायः अयं घटः इत्यस्मात् ज्ञानात् एव उत्पद्यते। तथापि एतयोः सिद्धान्तयोः किं मौलिकम् अन्तरम् इति प्रश्ने इदम् उत्तरं स्यात् यत् नैयायिकानाम् अनुव्यवसायः आत्मनि विद्यमानो धर्मः, तथा च मीमांसकानां ज्ञातता घटादौ विषये विद्यमानो धर्मः। एवं भूतभेदसत्वात् इमौ द्वौ अपि सिद्धान्तौ पृथक् पृथक् एव वर्तेते। इदानीं प्रकृतम् अनुसरामः इति नियमात् उक्तसिद्धान्ताभ्यां यथा ज्ञानस्य विषयः अन्यः भवति, तस्य ज्ञानस्य च फलम् अन्यद् भवति इति स्पष्टं जातं। तर्हि गङ्गायां घोषः इत्यस्य शैत्यपावनत्वविशिष्टतटं कथं लक्षणया उत्पद्यते? यतो हि ज्ञानस्य विषयः तटरूपार्थः कश्चित् अन्य एव, तस्य ज्ञानस्य फलं शैत्यपावनत्वरूपम् आगतम्। अतः प्रयोजनविशिष्टे शैत्यपावनत्वविशिष्टे वा तटे लक्षणा नैव भवितुमर्हति इति सिद्धान्तः स्थितः। अतः विशिष्टे लक्षणा नैवं। लक्षिते अर्थे विशेषाः शैत्यपावनत्वरूपाः भवितुम् अर्हन्ति। अर्थात् प्रथमं लक्षणया केवलं तटादि उपस्थिति अनन्तरं लक्षणामूलकव्यञ्जनया तस्मिन् तटादिरूपे लक्ष्ये अर्थे शैत्यपावनत्वप्रयोजनप्रतीतिः भवितुं शक्नोति। अमुमेव भावं मम्मटः प्रकटयति। विशेषास्युस्तु लक्षिते तटादौ ये विशेषाः पावनत्वादयस्ते चाभिधा तात्पर्यलक्षणाभ्यो व्यापारान्तरेण गम्याः, तच्च व्यञ्जन ध्वनन द्योतनादि शब्दवाच्यम् अवेशितव्यम्। इत्थं लक्षणामूलं व्यञ्जकत्वम् उक्तम्। इत्थम् आचार्य मम्मटः लक्षणामूलकं व्यञ्जकत्वम् उक्त्वा इदानीम् अभिधामूलं व्यञ्जकत्वं निरूपयितुम् उपक्रमते। अनेकार्थस्य शब्दस्य वाचकत्वे नियन्त्रिते संयोगाद्यैरवाच्यार्थ धीकृत व्यापृतिरञ्जनम्। अनेके अर्थाः वाच्यत्वेन यस्य तस्य अनेकार्थस्य अनेकत्र गृहीतशक्तिकस्य शब्दस्य वाचकत्वेन अभिधायां संयोगाद्यैः अनुपदमेव वक्ष्यमाणैः संयोगादिभिः प्रकरणादिभिः नियन्त्रिते प्रतिबद्धे सति एकत्र नियमते सति इत्यर्थः। अवाच्यार्थः तदा विधया प्रतिपादयितुम् अशक्यः तद्धीकृत तत्प्रतीति हेतुः या व्यापृतिः व्यापारः सा अंजनं व्यञ्जना वा इत्यर्थः। केचन शब्दाः नानार्थकाः भवन्ति,
किन्तु एतादृशानां शब्दानां समुपस्थितौ सन्देहे जायते यत् अस्य शब्दस्य कस्मिन् अर्थे तात्पर्यम्। तदा अस्यां स्थितौ अनुपदमेव वक्ष्यमाणैः अभिधा नियामक संयोगादिभिः हेतुभिः एकार्थे अभिधा नियम्यते। तथापि शब्दस्य अभिधाशक्त्या वाचकत्वे नियन्त्रिते सत्यपि अपरार्थस्य शब्दशक्ति महिम्ना योऽवबोधो जायते तत्र व्यापारः व्यञ्जनात्मकः एव। सम्प्रति अभिधा नियामक हेतवः के इत्याकाङ्क्षायां मम्मटः आह। संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिङ्गं शब्दस्यान्यस्य सन्निधिः सामर्थ्यं औचिति देशः कालः व्यक्तिः स्वरादयः शब्दार्थस्यानवच्छेदे विशेषस्मृतिहेतवः। इयं कारिका मूलतः भर्तृहरेः वाक्यपदीयग्रन्थस्य वर्तते। अनेकार्थस्य शब्दस्य एकार्थ नियन्त्रणकारकाः 14 हेतवः स्वीकृताः भर्तृहरिणा। ते च यथा संयोगः, विप्रयोगः, साहचर्यं, विरोधिता, अर्थः, प्रकरणं, लिङ्गम्, अन्यशब्दस्य सन्निधिः, सामर्थ्यं, औचित्यं, देशः, कालः, व्यक्तिः, स्वरादयः। कारिकास्थ आदिपदेन अभिनयादयो गृह्यन्ते। संयोगः काव्यप्रकाशकारः एतेषु अभिधानियामक हेतुषु प्रथमं हेतुं संयोगाख्यम् एवोदाहरति। सशङ्खचक्रो हरिः। संयोगस्य उदाहरणेऽस्मिन् हरिशब्दो नानार्थकः, यतो हि हरिशब्दः अधोलिखितेषु अर्थेषु प्रयुज्यते। यमानिलेन्द्रचन्द्रार्क विश्रुसिंहांशुवाजिषु सुकाहि कपिभेकेषु हरिर्ना कपिलेत्रिषु। अर्थात हरिशब्दः यम, अनिल, इंद्र, चंद्र, सूर्य, विष्णु, सिंह, रश्मि, अश्व, सुक, सर्प, भेक रूपार्थेषु प्रयुज्यते। अतोऽयं नानार्थकः शब्दः। यदि हरिशब्दः केनापि साधारण रूपेण प्रयुज्यते तर्हि सकलानाम् अर्थानाम् उपस्थितिः समकालमेव जायते। अतो वक्तुस्तात्पर्यं कस्मिन् अर्थे अस्ति इति सन्देहो भवति। तदा तस्य शब्दस्य एकार्थ नियमनं संयोगादि हेतुभिः एव जायते। यदा सशङ्खचक्रो हरिः इति रूपेण हरिशब्दः प्रयुक्तस् तदा हरिशब्दस्य सकलापि अर्थाः मानसव्यापाराः भवन्ति। किन्तु शङ्खचक्रयोः प्रसिद्धः संयोगः केवलं विष्णौ एव, नान्येषु केषुचित् अपि अर्थेषु। अतः अस्यां दशायां हरेः शङ्खचक्रसंयोगः एव विष्णुरूपम् अर्थं प्रकटयति। इत्यस्मात् कारणात् अत्र अभिधायाः नियामकः संयोगः हेतुः वर्तते। इदानीं यः द्वितीयः हेतुः अभिधायाः नियामकत्वे उक्तः तमहम् उपस्थापयामि। विप्रयोगः। विप्रयोगो नाम विश्लेषः। यस्य प्रसिद्धस्य वस्तुनः संयोगः यस्मिन् कस्मिन् वस्तुनि प्रसिद्धः तस्मादेव विश्लेषो नाम विप्रयोगः। वियोगो वा। आचार्य मम्मटः विप्रयोगस्य असङ्खचक्रो हरि इत्युदाहरणं ददाति। अत्र ययोः शङ्खचक्रयोः संयोगः विष्णौ पूर्वसिद्धः तयोरेव विरहात् हरिपदस्य अभिधा विष्णौ एव नियमयति, नान्येषु अर्थेषु। इत्थं भवन्तः तावत् हेतुद्वयं ज्ञातवन्तः, संयोगमपि ज्ञातवन्तः, विप्रयोगमपि ज्ञातवन्तः। तृतीयः हेतुः वर्तते साहचर्यं। साहचर्यनामकम् अभिधानियामकहेतुं भवतां पुरस्तात् अहम् उपस्थापयामि। मम्मटः साहचर्यस्य उदाहरणं रामलक्ष्मणौ ददाति। अत्र रामशब्दः नानार्थकः तथा च लक्ष्मणशब्दोऽपि। रामः पशुविशेषे स्यात् जामद्यग्ने हलायुधे राघवे चासिते श्वेते मनोज्ञेऽपि च वाच्यवत्। इत्थं रामशब्दस्य नानार्थका भवद्भिः कारिकायाः माध्यमेन दृष्टा एव। रामलक्ष्मणौ इत्युदाहरणेऽस्मिन् लक्ष्मणसाहचर्येण रामपदाभिधा दशरथपुत्रे नियमयति। अत्र लक्ष्मणशब्दोऽपि नानार्थक एव। लक्ष्मणशब्दः सारस दुर्योधनपुत्रादौ व्यवह्रियते, किन्तु अत्र लक्ष्मणसाहचर्यात् रामो न भार्गवादिः, रामसाहचर्यात् लक्ष्मणो न सारसादिः। इत्थम् उभयोः शब्दयोः वाचकत्वं साहचर्येण हेतुना दासर्थौ
नियम्यते। विरोधिता विरोधिता नाम संयोगो विप्रयोगश्च साहचर्यं विरोधिता चतुर्थो हेतु वर्तते। एवं क्रमेण विरोधिता नाम हेतुः। अत्र विरोधितायाः किम् उदाहरणं वर्तते भवन्तः पश्यन्तु। विरोधिता नाम प्रसिद्धं वैरं सहानवस्थानं च रामार्जुनगतिस्तयोः उदाहरणं ददाति मम्मटः विरोधितायाः। अत्र नामशब्दः नानार्थकः रामः पशुविशेषे स्यात् जामदग्ने हलायुधे इति प्रतिपादितत्वात्। अर्जुनशब्दोऽपि नानार्थकः पाण्डवार्जुनः कार्तवीर्यश्चेति रूपेण। यदि रामार्जुनगतिस्तयोः इति वाक्यं प्रयुक्तम् अस्ति चेत् द्वयोः विरोधिता संधानं करणीयं भवति। सा विरोधिता बद्यघातकरूपा भवति। किन्तु रामार्जुनयोः द्वयोः सहप्रयोगेण अर्थतारतम्यं न संगच्छेत्। अतः अर्जुन विरोधित्वात् रामो नाम परशुरामो भवति न तो दाशरथिः। तद्बध्यत्वात् अर्जुनः कार्तवीर्य एव न च पाण्डवादिः। अर्थात् विरोधितानुसन्धानेन रामपदस्य अभिधा भार्गवे अर्जुनपदस्य अभिधा कार्तवीर्ये च नियमयति नान्यत्र इति भावः। अर्थः नामकः हेतुः वर्तते। अयं पञ्चमः हेतुः वर्तते। 14 हेतुषु तावत् मम्मटः अर्थमपि व्याख्याति पुनश्च उदाहरणमपि प्रदर्शयति। मम्मटः अर्थस्य उदाहरणं स्थाणुं भज भवच्छिदे ददाति। अत्र स्थाणुपदं नानार्थकं। स्थाणुर्वाना ध्रुवः शङ्कुः स्थाणुरुद्रः उमापतिः। अर्थो नाम प्रयोजनम्। स्थाणुं भज भवच्छिदे अर्थात् संसार बंधन ध्वंसनाय स्थाणुं भज। अत्र संसार बंधन ध्वंसनं न संभवति स्थाणु शब्दस्य स्यूरूपात् अर्थात् ऋते। यतोहि स्थाणुपदस्य स्यूरूपार्थं विहाय अर्थान्तर स्वीकारे भवच्छेद रूपा योग्यता नास्ति। अतः अस्मिन् अर्थे स्थाणुपदस्य अभिधा केवलं भगवच्छिवे नियमयति नान्यत्र। प्रकरणं नामको हेतुः वर्तते। अतः भवन्तः प्रकरणं पश्यन्तु। मम्मटः प्रकरणस्य उदाहरणं सर्वं जानाति देवः ददाति। अत्र देवशब्दः इति वचनात् अत्रोदाहरणे राजामरादिरूप अनेकार्थस्य देवशब्दस्य वाचकत्वं कुत्र नियम्येत। तर्हि प्रकरणपर्यालोचनया सम्मुखस्थे बुद्धिस्थे राजनि युष्मदर्थे वाचकत्वं नियम्यते। अर्थात् सर्वं जानाति देवः इत्युक्तो देवतापरकः अर्थः कथं कर्तुं शक्यते। देवस्य नयन विषय अगोचरत्वात्। अतः प्रकरणमाहात्म्येन देवपदस्य वाचकत्वं युष्मदर्थे अर्थात् सम्मुखस्थे राजनि नियमयति। राजैव अत्र युष्मदर्थ बुद्धिस्थत्वात्। अत्र राजबोध्यक दूतकथारूपं प्रकरणं वर्तते। लिंगम लिंगम नाम असाधारणं धर्मः। मम्मटः कुपितो मकरध्वजः इत्युदाहरणं ददाति। अत्र मकरध्वजः नानार्थकः। यतोहि मकरध्वज शब्दः समुद्रस्य औषधिविशेषस्य कामदेवस्य च अर्थस्य वाचको वर्तते। किन्तु कुपितो मकरध्वजः इत्युदाहरणे कोपरूप असाधारण धर्मः कामदेवरूप अर्थात् ऋते नान्यत्र अन्वेति। अर्थात् मकरध्वजः इत्यस्य समुद्रपरक अर्थ स्वीकारे कोपधर्मः तस्मिन् अन्वेतुं न शक्नोति तत् अचेतनत्वात्। इत्थमेव मकरध्वजस्य औषधिपरक अर्थ स्वीकारेपि तस्मिन् कोपधर्मः न अन्वेति। अतो लिंगरूपेण असाधारण धर्मेण मकरध्वजशब्दः कामदेवार्थपरः। मकरो नक्रस्तदाकारः स एव ध्वजो यस्येति अनेकार्थस्य मकरध्वजशब्दस्य वाचकत्वं कोपरूपलिंगेन कामे मन्मथे नियम्यते। अन्य शब्द सन्निधि यस्य कस्यापि नानार्थक शब्दस्य एकार्थता शब्दांतर सन्निधानात् अपि निश्चिता भवति। स हेतुर्नाम अन्य शब्द सन्निधि। अर्थात् अन्य शब्द सन्निधेर नियामकत्वं देवस्य पुरारातेः रूपेण उदाहरति मम्मटः। अत्र देवपदस्य नानार्थकस्य वाचकत्वं सम्भुभिन्नस्य देवपदार्थस्य पुरारातित्व असंभवात् पुराराति शब्द सहयोगेन संभव शिवे नियम्यते। भगवता शंभुना पुरा पुरनामकस्य दानवस्य वधः कृतः। अतः सः पुरनामकस्य दानवस्य कृते आरातिः अर्थात् शत्रुः अभवत्। इत्थं यदि देवस्य पुरारातेः इत्यत्र नानार्थकस्य देवपदस्य अर्थः राजा क्रियते तर्हि पुरारातिपदेन सह संगतिर्न जायते।
इति कारणात् अस्य नानार्थकस्य देवपदस्य वाचकत्वं पुरारातिसन्धानेन भगवति संभौ नियम्यते। सामर्थ्यम्। मधुना मत्तः कोकिलः उदाहरणं वर्तते सामर्थ्यस्य। अत्र मधुशब्दो नानार्थको वर्तते। मधुपुष्परसेच्छौद्रे मध्ये नातु मधुद्रुमे वसन्तदैत्याभिचैत्रे स्यात् जीवन्त्यां तु योषिति। मादकतायाः वसन्ते एव न च अर्थान्तरे। अतोऽत्र मधुशब्दस्य वसन्तपरकोऽर्थः सामर्थ्यरूपनियामकत्वेन निश्चितो भवति। अत्र अयमपि प्रश्नः समुदेति यत् मधुशब्दस्य मध्यरूपार्थस्वीकारेऽपि कोकिलगतमादकतायाः सिद्धिर्भवितुमर्हति। अतः कथं न स्वीक्रियते मधुशब्दस्य मध्यपरकोऽर्थः? उत्तरति भवेन्नाम कोकिलगतमादकतायाः सिद्धिः मद्येनापि, किन्तु कोकिलगतमादकतायाः प्रसिद्धिः मद्येन नास्ति, प्रत्युत वसन्ते नैव वर्तते। अतः प्राधान्यत्व अपेक्षया मधुशब्दस्य एकार्थता वसन्ते नियमयति नान्यत्र इति भावः। औचिति। पातुवोदयितामुखम्। अत्र मुखं वर्तते नानार्थकम्। मुखं निःसरणे वक्त्रे प्रारम्भोपाययोरपि सध्यन्तरे नाटकादेः शब्देऽपि न नपुंसकम्। अत्र वह पदेन संबोध्य कामार्थपुरुषस्य आक्षेपो जायते। अतः कामार्थपुरुषस्य कामक्रियाशान्तिः सामुख्य वदनरूप अर्थवाचकस्य नानार्थकमुखपदस्य वदनरूपार्थस्वीकारे न भवितुमर्हति। मुखमात्रदर्शनेन कामक्रियासिद्धिः अनौचित्य परैव एतद्दशायां तस्य कामार्थपुरुषस्य कामक्रियासिद्धिः भार्यायाः अनुकूलतायामेव संभवति। अतो भार्यायाम् अनुकूलतायामेव तस्य कामार्थस्य कामाग्निप्रशमनकारक संभोगादिकार्यस्य उत्पत्तिः भवितुमर्हति। मुखमात्रेण कामार्थरक्षणं न संभवति। भार्या प्रतिकूलतां गता स्यात् तदपि वदनदर्शनं न सन्तोषकरम्। अतोऽत्र कामाग्नि समनौचित्यं सामुख्ये अनुकूलतापरके अर्थे एव न च वदने। देशः। देशो नाम नगरादिः। यत्र नगरादिः साक्षात् कथनेन सूच्यते तन्नाम देशः। ममटः भात्यत्र परमेश्वरः देशरूपनियामक हेतोः उदाहरणं प्रददाति। उदाहरणेऽस्मिन् परमेश्वर शब्दो नानार्थकः विष्णुपरकार्थवाचकत्वात् शिवपरकार्थवाचकत्वात् चेति, किन्तु भात्यत्र परमेश्वरः इति कथनेन तौ द्वावपि अर्थौ विष्णुशिवपरकौ न संगच्छेते। यतो विष्णोः वैकुण्ठे निवास प्रसिद्धित्वात् शिवस्य च कैलासे निवास प्रसिद्धित्वात्, किंच अत्र पदेन विष्णोः वा शिवस्य वा निवास संबंधिनी व्यापकतापि नश्यति, सर्वत्र समकालमेव निवासत्वात्। अतः अत्र देशरूपस्थानसूचकेन शब्देन परमेश्वर रूपनानार्थक शब्दस्य अभिधा राजनी रूपे अर्थे नियम्यते, न विष्णौ न च शिवे। कालः। कालो नाम दिवसादिः। ममटः चित्रभानुर्विभाति उदाहरति। चित्रभानवः किरणाः यस्येति विग्रहे अनेकार्थस्य चित्रभानुशब्दस्य वाचकत्वं दिने प्रयोगे सति सूर्ये रवौ नियम्यते, रात्रौ प्रयोगे च सति चन्द्रमसि नियम्यते। तयोस्तत्रैव दीप्ति आधिक्यात्। व्यक्तिः। व्यक्तिः स्त्री पुं नपुंसकलिङ्गानि मित्रं भाति मित्रो भाति इत्युदाहरणद्वयं प्रस्तौति व्यक्तेः। अत्र मित्रपदं मित्रं सुहृत् मित्रोर्कः इति रूपेण नानार्थकं, किन्तु मित्रमिति नपुंसकलिङ्गस्य शब्दस्य प्रयोगात् मित्रं पदं सुहृदि नियम्यति। मित्रो भाति इत्यत्र च मित्रशब्दस्य पुल्लिङ्गे प्रयोगात् वाचकत्वं सूर्ये नियम्यते। इदानीं भवतां समेषां पुरस्तात् विषयसङ्ग्रहः प्रस्तूयते। प्रस्तुतस्य अस्य पाठस्य प्रारम्भः मीमांसकानां ज्ञातता सिद्धांत विवेचनेन सह जातः आसीत्। मीमांसकानां ज्ञातता सिद्धान्तः कथम् आसीत् इति भवन्तः प्रस्तुतेन पाठेन ज्ञातवन्तः। तदनन्तरं लक्षणाव्यञ्जनायाः प्रपञ्चोऽयं समाप्तः। पुनश्च लक्षणामूलव्यञ्जनायाः प्रपञ्चः समारब्धः आसीत्। लक्षणामूलव्यञ्जनायां भवन्तः अभिधानियामक हेतूनां वर्णनं पठितवन्तः।
भवन्तः जानन्तु यत् लक्षणा अभिधा मूला व्यञ्जना कथं भवति। केचन शब्दाः नानार्थकाः मन्यन्ते अस्माकं शास्त्रे। तर्हि तेषां नानार्थकानां शब्दानां श्रवणानन्तरं श्रोतुः मनसि जिज्ञासा भवति यद् अस्य वक्तुः अस्मिन् नानार्थके पदे किं तात्पर्यं वर्तते। एतेन तु नानार्थकं पदं प्रयुक्तं वर्तते, अतः एतस्य नानार्थकस्य शब्दस्य कस्मिन् अर्थे वक्तुः तात्पर्यम् इति श्रोतुः मनसि सन्देहो जायते। तर्हि संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिंगं शब्दस्यान्यस्य सन्निधि सामर्थ्यम औचिति देशः कालो व्यक्तिः स्वरादयः शब्दार्थस्यानवच्छेदे विशेषस्मृति हेतवः। इमे 14 हेतवः वर्तन्ते। एतैः 14 हेतुभिः नानार्थकस्य शब्दस्य अभिधा एकस्मिन् अर्थे नियन्त्रिता भवति। तत्र यः प्रथमः हेतुः वर्तते संयोगाख्य, तस्य उदाहरणं भवन्तः पठितवन्तः, सशङ्खचक्रो हरिः। अत्र हरेः पदस्य अनेके अर्थाः वर्तन्ते। ते अर्थाः के सन्ति इति भवन्तः ज्ञातवन्तः कारिकामाध्यमेन। तेषु सर्वेषु अर्थेषु शङ्खचक्रस्य प्रसिद्धि तथा नास्ति प्रसिद्धा यथा भगवती विष्णु प्रसिद्धा वर्तते। अतः संयोगाख्य यः हेतु वर्तते सः हेतु अन्येभ्यः अर्थेभ्यः विष्णु नियमयति हरिपदस्य अभिधाम्। अत्र शङ्खचक्रस्य प्रसिद्धः सम्बन्धः भगवता विष्णुना सह वर्तते हरिपदस्य नान्येषु अर्थेषु अथवा नान्यैः अर्थैः सह। तदनन्तरं भवन्तः विप्रयोग नामकं हेतुं पठितवन्तः। विप्रयोगो नाम विश्लेषः। येन वस्तुना सह पूर्वं प्रसिद्धः सम्बन्धः आसीत् तस्मात् पूर्व प्रसिद्धात् वस्तुनः वियोगो नाम विश्लेषः। तस्य उदाहरणं मम्मटः ददाति असङ्खचक्रो हरि। अत्र हरिपदं पूर्ववत् नानार्थकं वर्तते, तथापि असङ्खचक्रो हरिः इति प्रस्तुतीकरणेन पूर्वं श्रोतुः मनसि आयाति एव अयं विचारः यत् असङ्खचक्रो हरिः अर्थात् पूर्वं संयोगः आसीत्, इदानीं स एव संयोगः नास्ति, अतः भगवती विष्णौ अभिधा नियमिता भवति। पुनश्च भवन्तः साहचर्यस्य उदाहरणं पठितवन्तः। साहचर्यस्य उदाहरणम् आसीत् रामलक्ष्मणौ। इत्थमेव भवद्भिः अनेके हेतवः प्रस्तुतेन पाठेन पठिताः। प्रस्तुतविवेचनेन सह अयं पाठः अत्रैव समाप्तिमेति। धन्यवादः।